सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन युवकः वणित् चिन्ताक्रान्तः सन् गुरोः समीपम् आगत्य, गुरुवर्य, वाणिज्ये महती हानिः जाता मम। अकिञ्चनः जातः अस्मि। अग्रे किं करणीयम् इति न ज्ञायते। कमपि अनुक्त्वा देशान्तरगमनम्, आत्महत्यया प्राणत्यागः वा शरणं मम इदानीम् इति वदन् बहुधा विलपितवान्। भवतः कष्टम् अहम् अवगच्छामि। भवान् तु वणिक्, लाभं हानिं च परिशील्य एव कार्ये प्रवृत्तिः भवताम्। अतः भवतः जीवने किं नष्टं किं च प्राप्तम् इति किञ्चित् परिशीलयाम तावत् इति अवदत् गुरुः। सः वणिग्युवकः एतं प्रस्तावम् अङ्गीकृतवान्। ततः गुरुणा एकं कागदं दत्तं। यद् नष्टं तद् कागदस्य वामभागे, यद् प्राप्तं तत् कागदस्य दक्षिणभागे च लेखनीयम् इति उक्त्वा गुरुः वाणिज्याय कियत् धनं निवेशितं, वित्तकोशे कियद् आसीत्, इदानीं च कियद् अस्ति, केन कियत् वञ्चितम् इत्यादिकं सर्वं लेखितवान्। वणिजा वामभागे तत्सर्वं लिखितम्। इदानीं दक्षिणभागे लेखनस्य आरम्भः भवतु इति उक्त्वा गुरुः अपृच्छत्। पत्नी भवन्तं त्यक्त्वा गता किम् इति। सा तु गृहे एव अस्ति इति अवदत् वणिक्। तत् दक्षिणभागे लिख इति संसूच्य गुरुः पुनः अपृच्छत्। भवतः पुत्राः कारागारे सन्ति किम् इति। न इति अवदत् वणिक्। एतदपि दक्षिणभागे लिख इति उक्त्वा भवतः विद्याभ्याससम्बद्धानि प्रमाणपत्राणि नष्टानि किम्, भवतः अनुभवाः विनष्टाः किम्, भवति स्थितानि कौशलानि विलुप्तानि किम् इत्यादीन् प्रश्नान् अपृच्छत्। न इति वदन् तान् अंशान् दक्षिणभागे अलिखत् वणिक्। अतः दक्षिणभागस्था आवली सुदीर्घा जाता। एतस्य दर्शनात् युवकस्य अन्तः उत्साहः प्रवृद्धः। सः गुरुम् अवदत्, गुरुवर्या, भवता किं ज्ञापयितुम् इष्यते इति मया इदानीम् अवगतम्। धनेन क्रेतुम् अयोग्याः बहवः अंशाः मयि सन्ति। आरोग्यम्, उत्साहः, आत्मीयतावर्षकाः, पत्नीपुत्रादयः, प्रोत्साहकाः सुहृदः, अमूल्यः अनुभवः इत्यादयः मयि सन्ति एव। धनहानिमात्रमेव महाहानिः न इति मया अवगतम्। इतः परं पुनरपि प्रयत्नं कृत्वा नूतनं वाणिज्यम् आरभ्य सफलतां प्राप्स्यामि इति।